मौलिं महेशपुत्रो व्याधभालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु ध्रानं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघ्नं पार्वतीपुत्रः शक्थनि पातु पाशभृतः जानुनि जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयो मोदकाहारो दिग्विदिक्षु च सिद्धितः वज्रतस्थिस्थतो वापि जाग्रतः स्वप्तो श्रतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रम् स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमः दुर्वया पूज्य विघ्नपम् राजा राजसुतो राजा पत्नी मंत्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजा प्रसादतः समन्त्रयन्त्रं या स्तोत्रं करे संलिख्य धारयेत् धन धान्य समृद्धि स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवदस्त्र द्रव्यं पयोधृतं यं यं कामं विध्याय न कुरुते कर्म किञ्चिन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुपर्णीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सः गणेशः प्रसादतः मौलिं महेशपुत्रो व्याधभालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु ध्रानं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघ्नं पार्वतीपुत्रः शक्थनि पातु पाशभृतः जानुनि जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयो मोदकाहारो दिग्विदिक्षु च सिद्धितः वज्रतस्थिस्थतो वापि जाग्रतः स्वप्तो श्रतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमः दुर्वया पूज्य विघ्नपम् राजा राजसुतो राजा पत्नी मंत्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजा प्रसादतः समन्त्रयन्त्रं या स्तोत्रं करे संलिख्य धारयेत् धन धान्य समृद्धि स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवदस्त्र द्रव्यं पयोधृतं यं यं कामं विध्याय न कुरुते कर्म किञ्चिन तं तं सर्वमवाप्नोति वक्रतुण्डप्रसादतः भृगुपर्णीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सः गणेशः प्रसादतः मौलिं महेशपुत्रो व्याधभालं पातु विनायकः
त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु ध्रानं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघ्नं पार्वतीपुत्रः शक्थनि पातु पाशभृतः जानुनि जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोऽग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयो मोदकाहारो दिग्विदिक्षु च सिद्धितः वज्रतस्थिस्थतो वापि जाग्रतः स्वप्तो श्रतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रम् स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमः दुर्वया पूज्य विघ्नपम् राजा राजसुतो राजा पत्नी मंत्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजा प्रसादतः समन्त्रयन्त्रं या स्तोत्रं करे संलिख्य धारयेत् धन धान्य समृद्धि स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवदस्त्र द्रव्यं पयोधृतं यं यं कामं विध्यायन कुरुते कर्म किञ्चिन तं तं सर्वमवाप्नोति वक्रतुण्ड प्रसादतः भृगुपर्णीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सः गणेश प्रसादतः मौलिं महेशपुत्रो व्याधभालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु ध्रानं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघ्नं पार्वतीपुत्रः शक्थनि पातु पाशभृतः जानुनि जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोऽग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयो मोदकाहारो दिग्विदिक्षु च सिद्धितः वज्रतस्थिस्थतो वापि जाग्रतः स्वप्तो श्रतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रम् स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमः दुर्वया पूज्य विघ्नपम् राजा राजसुतो राजा पत्नी मंत्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजा प्रसादतः समन्त्रयन्त्रं या स्तोत्रं करे संलिख्य धारयेत् धन धान्य समृद्धि स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवदस्त्र द्रव्यं पयोधृतं यं यं कामं विध्यायन कुरुते कर्म किञ्चिन तं तं सर्वमवाप्नोति वक्रतुण्ड प्रसादतः भृगुपर्णीतं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः सः गणेश प्रसादतः मौलिं महेशपुत्रो व्याधभालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्बो रक्षतु ध्रानं
मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करौ परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघ्नं पार्वतीपुत्रः शक्थनि पातु पाशभृतः जानुनि जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयो मोदकाहारो दिग्विदिक्षु च सिद्धितः वज्रतस्थिस्थतो वापि जाग्रतः स्वप्तो श्रतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रम् स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमः दुर्वया पूज्य विघ्नपम् राजा राजसुतो राजा पत्नी मंत्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजा प्रसादतः समन्त्रयन्त्रं या स्तोत्रं करे संलिख्य धारयेत् धन धान्य समृद्धि स्यात् तस्य नास्त्यत्र संशयः अस्य मन्त्रः ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडङ्गन्यासपूर्वकं हुत्वा तदन्ते विधिवदस्त्र द्रव्यं पयोधृतं यं यं कामं विध्याय न कुरुते कर्म किञ्चिना तं तं सर्वमवाप्नोति वक्रतुण्ड प्रसादतः भृगुवर्णितं यः स्तोत्रं पठते भुवि मानवः भवेदव्याहतैश्वर्यः स गणेश प्रसादतः।